सर्वेभ्यः नमस्कारः। अहमस्मि संजय कुमार रथः, राष्ट्रीयसंस्कृतविश्वविद्यालयस्य छात्रः। सर्वेभ्यः संस्कृतसप्ताहस्य शुभाशयाः। वस्तुतः संस्कृतसप्ताहः संस्कारस्य सप्ताहः, अस्माकं कुत्सितजीवनशैल्यां परिमार्जनस्य सप्ताहः, वृक्षाणां परिरोक्षणं सप्ताहः। अतः उच्यते वृक्षो रक्षति रक्षितः। इदानीं यदि वृक्षाणां रक्षा अस्माभिः क्रियते तर्हि वृक्षाः अस्माकं रक्षाः कुर्वन्ति। अतः संस्कृतवाङ्मयानुसारं वृक्षाणां परिरक्षणं संस्कृतछात्रेण प्रत्यक्षेण प्राकृतिक उपायेन च लघुनाटकरूपेण प्रस्तौष्यते। आगच्छन्तु सर्वादौ पश्यामः वृक्षेषु कथम् अधिकाधिकं फलानि आगच्छन्ति। वस्तुतः अहं वृक्षेषु 3G कटिंग कुर्वन् अस्मि, अर्थात् वृक्षस्य यत् अन्तिमभागं भवति, एतत् लताविशेषः भवति, अन्तिमभागम् एतत् अहं कर्तनं करोमि। एतत् कर्तनं कृतवान्, क्षिपामि। नाम कर्तनं करणेन पार्श्वे अधिकाः शाखाः वर्धन्ते, फलतः अधिकाः फलान्यपि आगच्छन्ति। पश्यन्तु, एतानि प्राकृतिकफलानि भवन्ति, स्वयमेव अधिकाधिकरूपेण आगच्छन्ति। एवमेव अनन्तरं वृक्षेषु रोगः इति कृषकस्य मस्तके वज्रं पतति। सः अधिकाधिकं धनं व्ययं करोति, तस्य नष्टं भवति, चिन्ता भवति। परन्तु अहं प्राकृतिक उपायेन रोगाणां निर्मूलनोपायाः कथयामि। वस्तुतः सर्वादौ निमपत्रं रात्रौ उष्णजले स्थापयन्तु, तदनन्तरं तत्र लशुनम् अपि स्थापयन्तु, गोमयं गोमूत्रम् एतत् सर्वं मिश्रणं कृत्वा वृक्षेषु सिञ्चनं कुर्वन्तु। अनन्तरं पश्यन्तु वृक्षाः कथं भविष्यन्ति। पश्यन्तु, एतत् अहं प्रत्यक्षेण कृतम् इति तस्मात् कथ्यते। इदानीं वृक्षेषु पुष्पाण्यपि आगतानि, फलान्यपि कतिपयेषु दिनेषु आगमिष्यन्ति। एतत् अस्माकं प्रयोगः भवति। पश्यन्तु, अत्र गोमयेन अस्माभिः कृतं। वस्तुतः एकः संस्कृतछात्रः सर्वं कर्तुं शक्नोति, यत् नाम ये ऊहापि कर्तुं न शक्नुवन्ति यस्मिन् विषये तत् कार्यं संस्कृतछात्राः कर्तुं शक्नुवन्ति। यतोहि संस्कृतात् एव सर्वम् उद्भूतं किल। अतः संस्कृतं जयतु, संस्कृतं जयतु, संस्कृतं जयतु, संस्कृतं जयतु भारतं। यदि संस्कृतं भवति तर्हि संस्कारः भवति, यदि संस्कारः भवति तर्हि ज्ञानं भवति, यदि ज्ञानं भवति तर्हि अस्माकं भारतवर्षं भवति, यदि ज्ञानं न भवति तर्हि अस्माकं भारतवर्षं कुतः वर्तते भोः? किञ्चित् आलोच्यन्तु। धन्यवादाः।